श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। तद्बुद्धयस्तमात्मानः तन्निष्ठसत्परायणः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषः। शक्नोति हैव यः सोढुं प्रकाशशरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः। राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। पुराण मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेता ते मे युक्ततमा मताः। इतिहास तेषामहं समुद्भर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम्। काव्य मय्येव मन आदस्व मयि बुद्धिं निवेशय विवसिष्यस मय्येव अथ ऊर्ध्वं न संशय। वेद यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। वेदांग ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृद्धा प्रसृता पुराणी। नात्यश्नुतस्तु योगोऽस्ति न चैकान्तमनस्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन। न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। इतिहास रागद्वेषवियुक्तेस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति। काव्य ग्रुप काव्य तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन। वेद निर्माणमोहाजितसङ्गदोष अध्यात्मनित्या विनिवृद्धकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैः गच्छन्त्यमूढा पदमव्ययं तत्। वेदांग ततः श्वेतैर्हरैर्युक्ते महति स्यन्दने स्थितौ माधव पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः। वेदांत तत्रेखाग्रं मनः कृत्वा यच्चिन्द्रियक्रियः उपवेशसने युञ्ज्यात् योगम् आत्मविशुद्धये। पुराण यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। ग्रुप इतिहास काव्य ग्रुप काव्य ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रुन् भुङ्क्ष्व राज्यं समृद्धं मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन्। टीम वेदांग न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तत्धाम परमं मम। टीम वेदांत मत्तः परतरं नान्यते किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। पुराण व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य तेन श्रेणोऽहमाप्नुयाम्। इतिहास
मन्मना भव मद्भक्तं मध्याजिमां नमस्कुरु मामे वैश्यसि युक्त्वैव मत्यानन्तं सुखमश्नुते। टीम काव्य ता तत्त्ववित्तु महाबाहो गुणकर्मविभागयो गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते. What a breathtaking finish! From Akshara to Antakshari, we have traveled through the entire landscape of the Gita today.